श्रीमन नारायणियम 89 तम दशकम वृकासुर कथां ऋगुपरीक्षणम् रमा जाने जाने यदि गतव भक्ते सुविभव नसंबद्य सद्यस्तदिह मदकृत्वा दशमिनाम् प्रशान्तिं कृत्वेव प्रदिशसि ततः काममखिलं प्रशान्तेषु क्षिप्रं न खलु भगवती च्युतिकथा सद्यप्रसादरुषितान्विधिशङ्करादीन् केजिल्विभो निजगुणानुगुणं भजन्तः भ्रष्टा भवन्दिबतकष्टमदीर्घदृष्ट्या स्पष्टं ब्रकासुर उदाहरणं किलास्मिन् शकुनिजः सदु नारदमेकदा त्वरिततोषमपृच्छदधीश्वरं स च दिदेशगिरीशमुपासितुं न तु भवन्तम् तपस्तप्त्वाघोरं स खलु कुपितः सप्तमदिने शिरश्छित्वा सद्य पुरहरमुपस्थाप्य पुरतः अधिक्षुद्रं रौद्रं शिरसि निधनं जगन्नाथाद्वव्रे भवति विमुखानां क्व शुभधीः मोक्तारम् बन्धमुक्तो हरिणपतिरिव प्रद्रवल्सोऽथरुद्रौ दैत्याद्भीत्या स्म देवो दिशि दिशि वलते पृष्ठतो दत्तदृष्टिः तूष्णीके सर्वलोके तव पदमधिरोक्ष्यन्तमुद्वीक्ष्य दूरादेवाग्रतस्त्वं पटुवटुवपुषा तस्थिषय दानवाय भद्रं ते शाकुनेया भ्रमसि किमधुना त्वं पिशाचस्य वाजा सन्देहश्चेन्मदुक्तौ तव किमुन करोष्यङ्गुलीम् अङ्गमौलौ इत्थं त्वद्वाक्यमूढ शिरसि कृतकर सोपतन् छिन्नपादम् भ्रंशाह्येवम् परो वासिदुरपि च गतिः शूलिनोऽपि त्वमेव भृगुं किल सरस्वतीनिकटवासिनस्तापशास्त्रिमूर्तिषु समादिशन्नधिकसत्त्वतां वेदितुम् अयं पुनरनादरादुदितरुद्धरोषे हरेऽपि च जिहिंसिषौ गिरिजया धृते त्वामगाल् सुप्तं रमाङ्गभुविपङ्गजलोचनं त्वां विप्रे विनिघ्नति पदेन मुदोत्थितस्त्वं सर्वं क्षमस्व मुनिवर्य भवेत् सदा मे त्वत्पादचिह्नमिह भूषणमित्यवादीः निश्चित्यते च सुदृढम् त्वयि बद्धभावा सारस्वता मुनिपरादधिरविमोक्षम् त्वामेवमच्युत पुनश्च्युतिदोषहीनम् सत्त्वोच्चैकतनुमेव वयम् भजामः जगत्सृष्ट्यादौ त्वां निगमनिबगैर्वन्दिभिरिव स्तुतं विष्णो सच्चित्परमरसनिर्द्वैतवपुषं परात्मानं भूम पशुपवनिताभाग्यनिभगं परीतापश्रान्त्यै पवनपुरवासि परिभजे